कर्तुराज्ञया प्राप्यते फलम् कर्म किं परम् कर्म तज्जडम् कृतिमहो दधौ पतनकारणम् फलमशाश्वतम् गतिनिरोधकम् ईश्वरार्पितम् नेच्छया कृतम् चित्तशोधकम् मुक्तिसाधकम् कायवाङ्मनः कार्यमुत्तमम् पूजनम् जपः चिन्तनम् क्रमात् जगत ईषदी युक्तसेवनम् अष्टमूर्तिभृत् देवपूजनम् उत्तमस्तवादुच्चमन्दतः चित्तजम् जपध्यानमुत्तमम् आज्यधारया श्रोतसासमम् सरलचिन्तनम् विरलतः परम् भेदभावनात् सोऽहमित्यसौ भावनाभिधा पावनीमता भावशून्य सद्भावसुस्थितिः भावनाबलात् भक्तिरुत्तमा हृत्सलेवनः स्वस्थता क्रिया भक्तियोग बोधाश्च निश्चितम् वायुरोधना लीयते मनः जालपक्षिवद्रोधसाधनम् चित्तवायवः चित्क्रियायुताः शाकयोधये शक्तिमूलका लयविनाशने उभयरोधने लयगतम् पुनर्भवति नो मृतम् प्राणबन्धना लीनमानसम् एकचिन्तना नासमेत्यदः नष्टमानसोत्कृष्टयोगिनः कृत्यमस्ति किम् स्वस्तितिम् यतः दृश्यवारितम् चित्तमात्मनः चित्वदर्शनम् तत्त्वदर्शनम् मानसम् तु किम् मार्गणे कृते नैव मानसम् मार्गार्जवात् वृत्तयस्त्वहम् वृत्तिमाश्रिताः वृत्तयो मनो विद्यहम् मनः अहमयम् कुतो भवति चिन्वतः ऐपतत्यहम् निज विचारणम् अहमिनासभाज्यहमहम् तया स्फुरति हृत्स्वयम् परमपूर्णसत् इदमहम् पदाभिक्यमन्वहम् अहमिलीनकेऽप्यलय सत्तया विग्रहेन्द्रिया प्राणधीतमः नाहमेकसत् तज्जडम् ह्यसत् सत्त्वभासिका चित्क्ववेतरा सत्तया हि चित् चित्तया ह्यहम् ईश जीवयोर्वेषधीभिदा सत्स्वभावतो वस्तु केवलम् वेषहानतः स्वात्मदर्शनम् ईशदर्शनम् स्वात्मरूपतः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयात् आत्मनिष्ठता ज्ञानवर्जित अज्ञानहीन चिज्ञानम् अस्ति किम् ज्ञातुमन्तरम्
बन्धमुक्त्यतीतं परं सुखम् विन्दतीह जीवस्तु दैविकः अहमपेतकम् निजविभानकम् महदिदं तपो रमणवागियम्